श्रीगणेशाय नमः। श्रीसरस्वत्यै नमः। श्रीवेदपुरुषाय नमः। गणनाथ सरस्वती रविशुक्रबृहस्पतीन् पञ्चैतान् संस्मरन् नित्यम् वेदवाणीं प्रवर्तयेत्। हरिः ॐ मा क्षतरसि यजोनिरासि क्षतरसि नाभिरसि मात्वा हिग्गोऽसि न हिग्गोऽसिः निखसादधृत बरतो वरुणः पस्त्या सवा साम्राज्याय सुकरतुः मृत्योः पाहि विद्योत्पाहि देवस्यत्वासवितुः परसवेश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्याम् अश्विनोर्भैखज्येन तेजसे ब्रह्मवर्चसा याभिषिञ्चा मे सरस्वत्यै भैखज्येन वीर्यायान्नाद्याय भिषिञ्चामीन्द्रस्येन्द्रियेण बलाय शरीरै जशसे भिषिञ्चामि कोशिकतमोऽसिकसमैत्वा कायत्वा सुश्लोक सुमङ्गलसत्यराजन्ना शिरो मे श्रीर्जशो मुखन्तविखिः केशाश्च शमशरूणि राजा मे पराणो अमृतज्ञो सम्राट् चक्षुर्विराट् श्रोत्रम् जिह्वा मे भद्रं वाङ्महो मनो मन्युः स्वराड्भामः मोदाः परमोदा अङ्गुलीरङ्गानि मे सह बाहू मे बलमिन्द्रियज्ञो हस्तौ मे कर्मवीर्यम् आत्माक्षतरमुरो मम पृष्टिर्मे राष्ट्रमुदरमग्गो सौग्रीवाशरोणि ऊरू अर्तनीजानुनी पिशो मेऽङ्गानि सर्वतः नाभिर्मे चित्तं विदज्ञानं पायुर्मे पचितिर्भासत आनन्दनन्दावाण्डौ मे भगः सौभाग्यं पसः जङ्घाभ्यां पद्भ्यां धर्मोऽस्मि शिरा जाप्रतिष्ठितः प्रतिक्षतरे प्रतितिष्ठामि राष्ट्रे प्रत्यशवेक् प्रतितिष्ठामि गोखु प्रत्यङ्गेख प्रतितिष्ठाम्यात्मन् प्रतिपराणेख प्रतितिष्ठामि पुष्टे प्रतिद्यावा पृथिव्योः प्रतितिष्ठामि च दने
त्रया देवा एकादशतरयस्त्रिघोषाः सुराधसः बृहस्पतिपुरोहिता देवस्य सवितुः सवे देवा देवैरवन्तु मा प्रथमाद्वितीयैर्द्वितीयास्त्रेतीयैस्त्रेतीयाः सत्येन सत्यं जतनेन जतन्यो जजुर्भिर्जजो गोखि सामभिः सामाञ्जृग्भिर्चः पुरोऽनुवाक्याभिः पुरोऽनुवाक्या जाज्याभिर्जाज्या बखट्का रैर्बखट्कारा आहुतिभिराहुतयो मे कामान् समृद्धयन्तु भूः स्वाहा लोमानि प्रयतिर्ममतवङ्गम आनतिरागतिः माग्गोसम्म उपनदृभसवस्थिमज्जाम आनतिः जद्देवादेवहेडनन्देवासश्चक्रेमाभयम् अग्निर्मातसमादेन सो विश्वान्मुञ्चतवग्गोहसः जदि दिवा जदि नक्तमेनाग्गुसि चक्रेमाभयम् वायुर्मातसमादेन सो विश्वान्मुञ्चतवग्गो हसः जदि जाग्रत् यद् स्वपन एनाग्गुसि चक्रेमाभयम् सूर्यो मातसमादेन सो विश्वान्मुञ्चतवग्गो हसः जद्ग्रामे जदरण्ये जत्सभायां जदिन्द्रिये जच्छूद्रे जदर्जे जदेनश्चक्रेमाभयम् जदेकस्या धिधर्मणि तस्या वयजनमसि जदापो अग्न्या इति वरुणेति शपामहे ततो वरुणनो मुञ्च अवभृथ निचुं पुननिचेरुरसि निचुं पुनः अवदेवैर्देवकृतमेनो यक्ष्यवमर्त्यैर्मर्त्यकृतं पुरुरावणो देवरिहसपाहि समुद्रे ते हृदयमप्स्वन्तः सन्तवाभिषन्तवोखधीरुतापः सुमित्रिया न आप ओखधयः सन्तो दुर्मित्रियास्तस्मै सन्तु जोस्मान् द्वेष्टिजञ्च भयं द्विखमः द्रुपदादिवमुमुचानः स्विन्नः स्नातो मलादिव पूतं पवित्रेणेवाज्यमापः शुन्धन्तो मैनसः उद्वयन्तमस्पर्शवः पश्यन्त उत्तरम् देवं देवत्रा सूर्यमगन्मज्यो तीर्थमम् अपो अद्यान्वचारिखगोरसेन समसृक्ष्महि पयसवानग्न आगमन्तं मासगो श्रेजभृच्चसा प्रजया च धनेन च एधोस्येधिहि महिषमिदसि तेजो मयि धेहि समाववर्ति पृथिवी समुखाः समुसूर्यः समुविश्वमिदं जगत्
वैश्वानर्ज्यो दृभूयासं विभून् कामान् विष्णवै भूः स्वाहा अभ्या दधामि समिधमग्ने व्रतपते त्वयि व्रतं च श्रद्धाञ्चोपैमीन्धेत्वा दीक्षितो अहं जतर ब्रह्म चक्षतरं च सम्यं चौचरतः सः तल्लोकं पुण्यं प्रतनेखं जतर देवाः सहाग्निना जतरेन्द्रश्च वायुश्च सम्यं चौचरतः सः तल्लोकं पुण्यं प्रतनेखं जतरसे दीर्न विद्यते अग्गोषु नाते अग्गोषोः पृच्यतां परुखा परुः गन्धस्ते सोममवतु मदाय रसो अच्युतः सिञ्चन्ति परिखिञ्चन्त्युत्सिञ्चन्ति पुनन्ति च सुरायै बभ्रवै मदे किन्तवो वदति किन्तवः धानावन्तं करं भिडमपूपवन्तमुत्थिनं इन्द्रप्रातर्जुघसवनः बृहदिन्द्राय गायतमरुतो भ्रतरहन्तमं जेन ज्योतिरजनयन्द्रेता वृधो देवं देवा यजाग्रेवि अध्वर्जो अदरिभिः सुतग्गो सोमं पवित्र आनय पुनाहीन्द्राय पातवे जो भूतानामधिपतिर्जसमिल्लोका अधिशरिताः ज ईशे महतो महांस्ते न गृह्णामि त्वामहं मयि गृह्णामि त्वामहम् उपयामगृहीतोऽसि शुभ्यां तवा सरस्वत्यै त्वेन्द्राय त्वा सुत्राम्ण एकतेजो निर्शुभ्यां तवा सरस्वत्यै त्वेन्द्राय त्वा सुत्राम्णे प्राणपामे अपानपाश्चक्षुपाः श्रोत्रपाश्च मे वाचो मे विश्वभेखजो मनसो सिद्धिलायकः अश्विना कृतस्य ते सरस्वती कृतस्येन्द्रेण सूत्राम्णा कृतस्य उपहूतस्य भक्षयामि समिद्ध इंद्र उखसामनीके पुरोरुचा पूर्वकृत्वा वृधानः त्रिभृद्देवैस्त्रिगोशताब्जरवा ऊर्जघान भृतरं विदुरो बवार नराशगोसः प्रतिशूरो मिमा नस्तनूनपात्प्रति यदनस्य धाम गोभर्पपावान्मधुना समञ्जन्हिरण्यैश्चन्द्री जजत्प्रचेताः ईडितो देवैर्हरिवां अभिष्टिरा जुह्वानो हविखा श्रद्धमानः पुरन्दरो गोत्रभिद्वज्रबाहुराया तु जदन्यमुपनो जुखानः जुखानो बर्हिर्हरिवान्न इन्द्रः प्राचीनगु सीदत प्रदिशा पृथिव्याः उर्प्रथाः प्रथमान् गुस्यो नमादित्यैरक्तं वसुभिः सजोखाः इन्द्रं दुरः कवख्योधा
वमानाभ्रेखाणं जन्तु जनयः सुपत्नीः द्वारो देवीरभितो विश्रयन्ता गुसुभिराभीरं प्रथमानामहोभिः उखासानक्ता बृहति बृहन्तं पयस्वती सुदुघे शूरमिन्द्रं मा तन्तुं ततं पेशसा संभयन्ति देवानां देवं जजतः सुरुक्मे दैव्यामिमानामनुखः पुरुत्रा होताराविन्द्रम् प्रथमासुवाच मूर्धन्यदनस्य मधुना दधाना प्राचीनन् ज्योतिर्हविखाभ्रेधातः तिसरो देवीर्हविखा वर्धमाना इन्द्रं जुघाना जनयो न पत्नीः अच्छिन्नन्तन्तुं पयसा सरस्वतीडा देवी भारती विश्वतूर्तिः त्वष्टा दधच्छुखममिन्द्राय वृषणे पाको चिष्टुर्जशे पुरूणि वृखा जजन्वृखणं भूरिरेता मूर्धन्यदनस्य समनक्तु देवान्न वनस्पतिरवसृष्टो न पाशैस्तमन्यासमञ्जन्छमिता न देवः इन्द्रस्य हव्यैर्जठरं प्रेणानः स्वदाति जतन्यं मधुना घृतेन स्तोकानामिन्दुं प्रतिशूर इन्द्रो वृखा यमाणो वृखवस्तुराखाट घृतप्रुखा मनसा मोदमानाः स्वाहा देवा अमृतामादयन्ताम् आयात्विन्द्रो वस उपन इह स्तुतः सधमादस्तु शूरः बावृधानस्तविखीर्जस्य पूर्वीर्द्यौर्नक्षत्रमभिभूतिपुख्यात आन इन्द्रो दूरादान आसादविष्टिकृतवसेजा सद्ग्रह ओजिष्ठे भृन्द्रेपद्रवज्रबाहुः संज्ञे समत्सूत्रबणिः प्रेतन्यून्न आन इन्द्रो हरिभृजात्वर्चार्बाचीनो वसेराधसे च तिष्ठाति वज्रीमघवाभिरप्षीमन् जद्न्यमनुनो बाजसातौ त्रातारमिन्द्रमवितारमिन्द्रगो हवे हवे सुहवग्गो शूरमिन्द्रं भयामि शुक्रं पुरुहूतमिन्द्रग्स्वस्तिनो मघवाधात्विन्द्रः इन्द्रः सुत्रामास्ववां अवोभिः सुमृणीको भवतु विश्ववेदाः बाधतां द्वेखो अभयं कृणोतु सुवीर्यस्य पतयः स्याम तस्य वयज्ञो सुमतौ जतनीयस्यापि भद्रेशौ मनसे स्याम ससुतरामास्ववां इन्द्रो अस्मे आराच्यद्वेखः स नु तर्जुयोतु आमन्द्रैरिन्द्र हरिभृजा हिमयूररोमभिः मात्वा केचिन्नियमन्विन्नपाशिनोति धन्वे
वतां इहि एवेदिन्द्रं बृखणं वज्रबाहुं वसिष्ठा सो अभ्यर्चन्त्यर्कैः सनस्तुतोभिरवधातु गोमद्यूयम् पात स्वस्तिभिः सदा नः समिद्धो अग्निरश्विना तप्तो घर्मोऽभिराट्सुतः दुहे धेनुः सरस्वती सोमग्गो शुक्रमिहेन्द्रियं तनूपाभिखजासुतेष्विनो भा सरस्वती मध्वारजागुषीन्द्रियमिन्द्रायपथिभिर्वहान्न इन्द्रायेन्दुगो सरस्वती नराशगो सेननग्नहुं अधातामश्विना मधुभेखजम्भिखजासुते आजुह्वाना सरस्वतीन्द्रायेन्द्रियाणिर्बीर्जम् ईडाभिर्श्विना विखग्गो समोर्जग्गो सग्गो रयिन्दधुः अश्विना नमुचेः सुतग्गो सोमग्गो शुक्रं परिसृता सरस्वती तमा भारदबर्हि खेन्द्रा यपातवे कवखयो नव्यचस्वतीरश्वियान्न दूरो दिशः इन्द्रो न रोदसी उभे दुहे कामान् सरस्वती उखासानक्तमश्विना दिवेन्द्रगो सायमिन्द्रियैः सञ्जानाने सुपेशसा समञ्जाते सरस्वत्या पातन्नो अश्विना दिवा पाहि नक्तगो सरस्वती दैव्या होताराभिखजा पातमिन्द्रगो स चासूते तिस्रस्त्रेधा सरस्वत्यश्विना भारतीडा तीव्रं परिसृता सोममिन्द्र यशुखुर्मदम् अश्विना भेखजं मधुभेखजन्नः सरस्वती इन्द्रे त्वष्टा जशः श्रियगुरूपगु रूपमधुः सुते ऋतुथेन्द्रो वनस्पतिः शशमानः परिसृता कीलालमश्विभ्यां मधुदुहे धेनुः सरस्वती गोभिर्न सोममश्विनामासरेण परिसृता समधातगो सरस्वत्या स्वाहेन्द्रे सुतं मधु अश्विना हविरिन्द्रियन्नमुचेर्धिया सरस्वती आशुक्रमासुराद्वसुमघमिन्द्रा यजभ्रिरे जमश्विना सरस्वती हविखेन्द्रमवर्धयन्न सबिभेदबलं मघन्नमुचावासुरे स च तमिन्द्रं पशवः स चाश्विनो भा सरस्वती दधानाभ्यनुखतः विखाजन्य इन्द्रियैः ज इन्द्र इन्द्रियं दधुः सविता वरुणो भगः ससूत्रामाह विखपतिर्जजमानाय सश्यत सविता वरुणो दधद्य जमाना यदा सुखे आदत्तनमुचेर्वसुसूत्रमा बलमिन्द्रियम् वरुणः क्षतरमिन्द्रियं भगेन सविता श्रियम् सूत्रमा जशसा बलं दधाना जज्ञमाशत अश्विना गोभिरिन्द्रियमश्वेभिर्बीर्जं बलं हविखेन्द्रगो सरस्वती जजमानमवर्धयन्न ताना सत्या सुपेशसा हिरण्यवर्तनी नरा सरस्वती हविखमतीन्द्रकर्मसु नो बत
ताभिखजासु कर्मणा सासु दुघा सरस्वती सभ्रतरहा शतकरतुरिन्द्राय दधुरिन्द्रियम् जुवग्गो सुरामश्विना नमुचा वासुरे स च विपिपानाः सरस्वतीन्द्रं कर्म स्वावत पुत्रमिव पितरावश्विनोभेन्द्रावथुः काव्यैर्दग्गो सनाभिः जत्सुरामम्भ्यपिबः शचीभिः सरस्वती त्वामघवन्न विष्णक जस्मिन् शवास अरेख भास उक्षणोऽब्बशा मेघा अवसृष्टा स आहुताः कीलालपे सोमपृष्ठाय वेधसे ह्रदामतिञ्जनय चारुमग्नये अहाभ्यग्ने हविरास्येते सुरुचिवघृतञ्चं विवसो मः वाजसनिगूरयेमस्मे सुवीरं प्रशस्तन्धेहि जशसं बृहन्तम् अश्विना तेजसा चक्षुः प्राणेन सरस्वती बीर्जम् वाचेन्द्रो बलेनेन्द्रा यदधुरिन्द्रियम् गोमदुःखुना सत्याश्वावद्यातमश्विना वृत्तिरुद्रा नृपाज्यम् न यत्परो नान्तर आदधरेखतवृखन्वसु दुःशग्गो सोमर्त्यो रिपुः तान आवोढमश्विना रयिं पिशङ्गसन्दृशम् दृष्ण्याभरिवो विदम् पावकानः सरस्वती बाजे भृब्बाजिनीवती जदन्यं बष्टुधिया वसुः चोदयित्रीषु नृतानां चेतन्ति सुमतीनाम् जदन्यं दधे सरस्वती महो अर्णः सरस्वती प्रचेतयति केतुना धियो विश्वा विराजति इन्द्राया हि चित्रभानो सुता इमे त्वायवः अन्वीभिस्तना पूता सह इन्द्राया हि धिये खितो विप्रजूतः सुतावतः उपब्रह्माणि बाघतः इन्द्राया हि तुजा उपब्रह्माणि हरिवः सुते दधिक्वनश्च नः अश्विना पिबतां मधु सरस्वत्या सजोखसा इन्द्रः सुत्रामावृतरः जुघन्ताग्गु सोम्यं मधु हरिः ॐ श्री वेदपुरुषार्पणमस्तु।